Navagraha Pidahara Stotra is a prayer to all the planets to bless us even if they are not well placed in our birth chart or kundalini. Listening to this stotra daily is very beneficial. Navagraha Pidahara Stotra. ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रवीः रोहिणीश सुधामूर्ति सुधागात्रा सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विधुः भूमिपुत्रो महातेज जगतां भयकृत्सदा वृष्टिकदृष्टिहर्ता च पीडां हरतु मे कुजाः उत्पातरूपो जगतां चंद्रपुत्रो महाद्युतिं सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधाः देवमंत्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसंपूर्णां पीडां हरतु मे गुरुः दैत्यमंत्री गुरुस्तेषां प्राणदश्च महामतिः प्रभुस्तारा ग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षा शिवप्रियः दीर्घाचारा प्रसन्नात्मां पीडां हरतु मे शनिः महाशिरा महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुश्चूर्ध्वकेशश्च पीडां हरतु मे शिखिः अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः इति श्रीनवग्रहपीडाहरस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु श्रीगुरुभ्यो नमः हरिः ओम्।